व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् चराचरं त्वं पदं दर्शितं येन तस्मै श्री गुरवे नमः अज्ञानं सिग्नान्तस्य ज्ञानाञ्जनशलाकया चक्षुर्निमिलितं येन तस्मै श्रीगुरवे नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् चराचरं त्वत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः चिन्मयं व्यापितं सर्वं त्रैलोक्यं सचराचरम् आसित्वं दर्शितं येन तस्मै श्रीगुरवे नमः गुणातीतो रूपातीतरोकारः गुणरूपं विहीनत्वं तस्मै श्रीगुरवे नमः गुरूणां हर्षये नित्यं गुरुपादाभिवन्दितं गुरूणाम् अग्रजं श्रेष्ठं तस्मै श्रीगुरवे नमः ध्यानमूलं गुरोर्मूर्ति पूजमूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मुक्तिमूलं गुरोर्कृपा त्वं पिता त्वं शमे माता त्वं बन्धु त्वं सदेवता संसारप्रीतिभङ्गाय तस्मै श्रीगुरवे नमः संसार